आगच्छन्। अरे रवि, त्वम् अत्र किं करोषि? विद्यालयस्य समयः तु आरब्धः। मित्र अमित्, अहं तु केवलं किञ्चित् कालं क्रीडामि। विद्यालयं तु प्रतिदिनं गच्छामि एव। किन्तु अद्य गुरव नूतनं पाठं शिक्षयिष्यन्ति। यदि त्वं न गच्छसि तर्हि पाठः न अवगम्यते। तु गृहकार्यमपि न कृतवान्। विद्यालये गत्वा गुरुजीमा दण्डयिष्यन्ति। मित्र, भयात् पलायनं न उचितम्। शिष्टाचारः एव विद्यार्थीजीवनस्य अलङ्कारः। यदि त्रुटिः भवति तर्हि क्षमायाचनं करणीयम्। किं तव मतेन अहम् इदानीं विद्यालयं गच्छेयम्? न केवलं गच्छ, अपि तु मनसा दृढसङ्कल्पं कुरु। अहं प्रतिदिनं समये विद्यालयं गमिष्यामि। त्वं सत्यं वदसि मित्र। खेलः आवश्यकः अस्ति, किन्तु अध्ययनं तु अधिकम् आवश्यकम्। एवमेव, समयः सुवर्णसमः अस्ति। यः समयं न रक्षति तं समयः न रक्षति। अहो, सुन्दरं वाक्यम्। चल मित्र, वयं शीघ्रं विद्यालयं गच्छामः। साधु, मार्गे गच्छन्तौ पाठमपि पुनरावृत्तिं कुर्मः। धन्यवादः। चलतु। विद्यालयसमयः। यूयं सर्वे विद्यालयं गच्छत, पुनः मिलिष्यामः।